ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಇಂದು ಮಾಘ ಅಮಾವಾಸ್ಯೆ. ಈ ಅಮಾವಾಸ್ಯೆಯನ್ನು ಮೌನಿ ಅಮಾವಾಸ್ಯೆ ಅಂತ ಕೂಡ ಕರೀತಾರೆ. ಯಾಕೆ ಅಂತ ವಿಡಿಯೋದಲ್ಲಿ ಮುಂದೆ ಹೇಳ್ತೇನೆ. ಮೌನಿ ಅಮಾವಾಸ್ಯೆ ಪಾಪ, ಗ್ರಹದೋಷ ಹಾಗೂ ಪಿತೃದೋಷವನ್ನು ನಾಶ ಮಾಡುವ ಅಮಾವಾಸ್ಯೆ. ಈಗ ನಡೆಯುತ್ತಿರುವ ಮಹಾಕುಂಭಮೇಳದಲ್ಲಿ ಮೌನಿ ಅಮಾವಾಸ್ಯೆ ತುಂಬಾ ಪ್ರಾಮುಖ್ಯತೆಯನ್ನು ಪಡೆದುಕೊಂಡಿದೆ. ಈ ಬಾರಿ ನಡೆಯುತ್ತಿರುವ ಮಹಾಕುಂಭಮೇಳ 144 ವರ್ಷದ ನಂತರ ಬಂದಿರುವುದು. ಈ ಅಮಾವಾಸ್ಯೆಯಂದು ಮಹಾಕುಂಭಮೇಳ ನಡೆಯುತ್ತಿರುವ ಪ್ರಯಾಗ್ರಾಜಲ್ಲಿ ತೀರ್ಥ ಸ್ನಾನ ಮಾಡಿದ್ರೆ ಸಕಲ ಪಾಪ ಮತ್ತು ದೋಷಗಳು ನಾಶವಾಗ್ತವೆ. ಪ್ರಯಾಗ್ರಾಜಲ್ಲಿ ತ್ರಿವೇಣಿ ಸಂಗಮವಿದೆ. ತ್ರಿವೇಣಿ ಸಂಗಮ ಗಂಗಾ, ಯಮುನಾ ಹಾಗೂ ಸರಸ್ವತಿ ನದಿ ಸಂಗಮವಾಗುವ ಜಾಗ. ನಮ್ಗೆ ಅಲ್ಲಿಗೆ ಹೋಗ್ಲಿಕ್ಕೆ ಆಗುದಿಲ್ಲ. ಯಾರಿಗೆ ಅಲ್ಲಿಗೆ ಹೋಗ್ಲಿಕ್ಕಾಗುದಿಲ್ವೋ ಅಂತವರು ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಬೆಳಿಗ್ಗೆ, ಮಧ್ಯಾಹ್ನ ಹಾಗೂ ಸಂಜೆ ಕೇಳಿದ್ರೆ ಮಹಾಕುಂಭಮೇಳದಲ್ಲಿ ತೀರ್ಥ ಸ್ನಾನ ಮಾಡಿದ ಫಲ ಸಿಗ್ತದೆ. ಇದು ಗಂಗಾತಾಯಿಯ ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರ. ಈ ಮಂತ್ರವನ್ನು ಶಂಕರಾಚಾರ್ಯರು ಬರೆದಿರುವುದು. ಈ ಮಂತ್ರದಿಂದ ಸಿಗುವ ಬೇರೆ ಫಲಗಳು ಏನೇನಂದ್ರೆ ವಾಂಛಿತ ಫಲ ಅಂದರೆ ಬೇಕಾದ ಫಲಪ್ರಾಪ್ತಿ ಮತ್ತು ರೋಗನಾಶ. ಜೊತೆಗೆ ಈ ಮಂತ್ರದಿಂದ ಮನಸ್ಸು ಹಾಗೂ ಶರೀರ ಶುದ್ಧವಾಗ್ತದೆ ಹಾಗೂ ದುಃಖ ಮತ್ತು ಕಷ್ಟಗಳು ನಾಶವಾಗ್ತವೆ. ಇವತ್ತು ಸ್ನಾನ ಮಾಡುವ ನೀರಿಗೆ ಗಂಗಾಜಲ ಅಥವಾ ತುಳಸಿಯ ನೀರನ್ನು ಹಾಕಿ ಸ್ನಾನ ಮಾಡಿ. ತುಳಸಿಯ ನೀರು ಯಾಕಂದ್ರೆ ತುಳಸಿಯಲ್ಲಿ ಸರ್ವತೀರ್ಥ ಇರ್ತದೆ. ಈಗ ಮಾಘ ಅಮಾವಾಸ್ಯೆಯನ್ನು ಮೌನಿ ಅಮಾವಾಸ್ಯೆ ಅಂತ ಯಾಕೆ ಕರೀತಾರೆ ಅಂತ ತಿಳ್ಕೊಳ್ವ. ಮಾಘ ಅಮಾವಾಸ್ಯೆಯಂದು ಮುನಿಗಳು ಆಧ್ಯಾತ್ಮಿಕ ಜ್ಞಾನ ವೃದ್ಧಿಗೆ ಮೌನ ವ್ರತಾಚರಣೆ ಮಾಡ್ತಿದ್ರು. ಹಾಗಾಗಿ ಈ ಅಮಾವಾಸ್ಯೆಗೆ ಮೌನಿ ಅಮಾವಾಸ್ಯೆ ಅನ್ನುವ ಹೆಸರು ಬಂತು. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ದುರ್ಗಾ ಸಹಸ್ರನಾಮ ಸ್ತೋತ್ರ ಯಾವ ಪುರಾಣದಲ್ಲಿ ಸಿಗುತ್ತದೆ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಬಿ, ಸ್ಕಂದ ಪುರಾಣ. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಹೇಮಾ ಭುವಿತ್. ಹೇಮಾ ಅವರೇ, ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಪ್ರಯಾಗ್ರಾಜ್ ಯಾವ ರಾಜ್ಯದಲ್ಲಿದೆ? A, Madhya Pradesh, B, Uttar Pradesh, C, Maharashtra, D, Gujarat. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಮೌನಿ ಅಮಾವಾಸ್ಯೆ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಗಂಗಾಯೇ ನಮಃ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ಗಂಗಾ ಸ್ತೋತ್ರಮಿದಂ ಭವಸಾರಂ ವಾಂಛಿತಫಲದಂ ವಿಮಲಂ ಸಾರಂ ತವ ಚೇನ್ಮಾತಃ ಸ್ರೋತಃ ಸ್ನಾತಃ ಪುನರಪಿ ಜಠರೇ ಸೋಪಿ ನ ಜಾತಃ ರೋಗಂ ಶೋಕಂ ತಾಪಂ ಪಾಪಂ ಹರ ಮೇ ಭಗವತಿ ಕಮತಿ ಕಲಾಪಂ. ಗಂಗಾ ಸ್ತೋತ್ರಮಿದಂ ಭವಸಾರಂ ವಾಂಛಿತಫಲದಂ ವಿಮಲಂ ಸಾರಂ ತವ ಚೇನ್ಮಾತಃ ಸ್ರೋತಃ ಸ್ನಾತಃ ಪುನರಪಿ ಜಠರೇ ಸೋಪಿ ನ ಜಾತಃ ರೋಗಂ ಶೋಕಂ ತಾಪಂ ಪಾಪಂ ಹರ ಮೇ ಭಗವತಿ ಕಮತಿ ಕಲಾಪಂ. ಗಂಗಾ ಸ್ತೋತ್ರಮಿದಂ ಭವಸಾರಂ ವಾಂಛಿತಫಲದಂ ವಿಮಲಂ ಸಾರಂ ತವ ಚೇನ್ಮಾತಃ ಸ್ರೋತಃ ಸ್ನಾತಃ ಪುನರಪಿ ಜಠರೇ ಸೋಪಿ ನ ಜಾತಃ ರೋಗಂ ಶೋಕಂ ತಾಪಂ ಪಾಪಂ ಹರ ಮೇ ಭಗವತಿ ಕಮತಿ ಕಲಾಪಂ. ಗಂಗಾ ಸ್ತೋತ್ರಮಿದಂ ಭವಸಾರಂ ವಾಂಛಿತಫಲದಂ ವಿಮಲಂ ಸಾರಂ ತವ ಚೇನ್ಮಾತಃ ಸ್ರೋತಃ ಸ್ನಾತಃ ಪುನರಪಿ ಜಠರೇ ಸೋಪಿ ನ ಜಾತಃ ರೋಗಂ ಶೋಕಂ ತಾಪಂ ಪಾಪಂ ಹರ ಮೇ ಭಗವತಿ ಕಮತಿ ಕಲಾಪಂ. ಗಂಗಾ ಸ್ತೋತ್ರಮಿದಂ ಭವಸಾರಂ ವಾಂಛಿತಫಲದಂ ವಿಮಲಂ ಸಾರಂ ತವ ಚೇನ್ಮಾತಃ ಸ್ರೋತಃ ಸ್ನಾತಃ ಪುನರಪಿ ಜಠರೇ ಸೋಪಿ ನ ಜಾತಃ ರೋಗಂ ಶೋಕಂ ತಾಪಂ ಪಾಪಂ ಹರ ಮೇ ಭಗವತಿ ಕಮತಿ ಕಲಾಪಂ. ಗಂಗಾ ಸ್ತೋತ್ರಮಿದಂ ಭವಸಾರಂ ವಾಂಛಿತಫಲದಂ ವಿಮಲಂ ಸಾರಂ ತವ ಚೇನ್ಮಾತಃ ಸ್ರೋತಃ ಸ್ನಾತಃ ಪುನರಪಿ ಜಠರೇ ಸೋಪಿ ನ ಜಾತಃ ರೋಗಂ ಶೋಕಂ ತಾಪಂ ಪಾಪಂ ಹರ ಮೇ ಭಗವತಿ ಕಮತಿ ಕಲಾಪಂ. गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं। तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं। तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं। तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं। तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं। तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं। तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं। तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं। तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं। तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं। तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं। तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं। तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं। तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं। तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं। तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं। तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं। तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्। गङ्गास्तोत्रमिदं भवसारं वाञ्छितफलदं विमलं सारं तव चेन्मातः स्रोतः स्नातः पुनरपि जठरे सोऽपि न जातः। रोगं शोकं तापं पापं हर मे भगवति कमतिकलापम्।